अस्ति, किन्तु भारतदेशः सर्वस्मिन् विश्वे स्वस्य प्रतिभां प्रदर्शनं कर्तुं संलग्ना। भारतस्य प्रतिभा, भारतस्य सांस्कृतिकचेतनत्वं विश्वस्य मार्गदर्शनं कुर्वदस्ति। अहोभाग्यम् अस्माकमपि यत् वयं भारतदेशे समुत्पन्नाः, स्वस्वगृहे एतस्यां विपदि अपि धैर्येण एतस्याः विपदः सम्मुखीकरणं कुर्वन्तः स्म। तथापि अस्माकं सांस्कृतिकचेतनत्वं जागृतं स्यात्। तकनीकी प्रयोगेन वयं सर्वे मिलन्तः स्मः। विघ्नानि भवन्ति एव जीवने, तेषां सम्मुखीकरणं स्वाभाविकम् अस्ति। अतः वयं सर्वेपि स्वस्था भवामः। शीघ्रं कोरोना विषाणु अस्माकं देशात् बहिर्गच्छेत्, समाप्तमे विश्वं शान्तं भवेत् इति प्रार्थयामः। इदानीम् अद्यतन विषयः अस्ति गीतायां कर्मयोगः इति। गीतायां महत्त्वविषये किं वर्णयितुं शक्यं? गीता सुगीता कर्तव्या किमन्ये शास्त्रविस्तरैः, या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृता। सर्वोपनिषदो गावो दोग्धा गोपालनंदना, पार्थो वत्सः सुधीर्भोक्ता, दुग्धं गीतामृतं महत् इति एवं कथित्वा गीताया महत्त्वं कथितमस्ति। भगवता चतुर्विध सृष्टि, जरायुज, अंडज, जोनिज तथा उद्बीज इति अस्ति। तत्र 84 योनिषु मानव योनि एव केवलं योग योनि अस्ति। अन्याः योनयः सर्वाः अपि भोग योनयः इति अस्ति। केवलं मानवः एव एतादृशी योनि यस्मिन् मानवः आत्मोद्धारं कर्तुं शक्नोति। तन्निमित्तं भगवता श्रीकृष्णेन अर्जुनः माध्यमः कृतः अस्माकं सर्वेषां मार्गदर्शनाय। अर्जुन अद्भुतः शिष्यः आसीत् इति तु निश्चप्रचमेव। यतोहि यावत्पर्यन्तं शिष्यत्वम् अर्जुनेन न अङ्गीकृतं तावत्पर्यन्तं भगवता कृष्णेन गीतायां तत्र अस्ति भक्तियोगः, ज्ञानयोगः, कर्मयोगः इति। त्रिविधसूत्रेषु एव मानव जीवनं निबद्धमस्ति। तत्र मानवः यः अस्ति, पूर्वमेव मया उक्तं यत् भोगयोनिः अस्ति, योगयोनिः अस्ति, न तु भोगयोनिः। अतः गीतायां कर्मयोगः इति त्रिषु योगेषु, भक्तियोग, ज्ञानयोग, कर्मयोगेषु गीतायां कर्मयोगस्य यावत् प्राधान्यमस्ति तावदेव प्राधान्यं भक्तियोगस्य कर्मयोगस्य अपि अस्ति। परन्तु गीतायां कर्मयोग विषयः तात्कालिक समसामयिक दृष्टौ वयं पश्यामः, यदि कर्मयोगस्य विषये महत्त्वं तु सर्वश्रेष्ठ एव। यतोहि द्वितीयाध्यायः यदि वयं गीता सम्पूर्णं गीतामपि पश्यामः तर्हि तत्र प्रायः द्वितीयाध्यायतः भगवता श्रीकृष्णेन कर्मयोगस्य, गीतायां कर्मयोगस्य सूत्रपातः कृतः अन्तिमाध्यायपर्यन्तं, यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः, तावत्पर्यन्तं बहुषु जीवनसूत्रेषु अर्थात् बहुभिः श्लोकैः भगवता कृष्णेन गीतायाः विषये तत्र अस्माकं मार्गदर्शनं कृतमस्ति। इदानीं द्वितीयाध्यायम् एव पश्यामः चेत् तत्र द्वितीयाध्यायस्य 47तमः श्लोकः अस्ति। कर्मण्य प्रसिद्धः श्लोकः। वयं सर्वेपि एतस्य श्लोकस्य विषये प्रायः जानीमः। तत्र कर्मण्येवाधिकारास्ते मा फलेषु कदाचन, मा कर्मफल हेतुर्भूर्मा ते संगोऽस्त्वकर्मणि। एतस्य श्लोकस्य यदि द्वितीयाध्यायस्य 47तमः श्लोकः अस्ति। ते अधिकारः कर्मणि एव अस्ति। अर्थात् मानवस्य अधिकारः कर्मणि एव। फलेषु कदाचन मा,
कर्मण्येव अधिकारास्ते मा फलेषु कर्मणि एव ते अधिकाराः फलेषु कदाचन। अर्थात हे अर्जुन, अर्जुन इति माध्यम वयं सर्वेपि स्म। भवतः अधिकारः केवलं कर्मकरणे एव अस्ति, फलस्य इच्छायां नास्ति। यतोहि फलं भवतः हस्ते नास्ति, एतत् निश्चितमेव अस्ति। वयं यत् कर्म कुर्मः तस्य फलं तु निश्चितम् अस्ति अस्माकं हस्ते न, परन्तु फलं तु मिलति एव। यत् तादृशं कर्म भवति तादृशं फलं निश्चितं भवति। कर्म फल हेतुर्महाभूः, यतोहि कर्मफल भवता अस्माकं हस्ते नास्ति, अतः कर्मणा फलस्य हेतुः अपि न भूः। महा ते संगो अस्तु अकर्मणि, और ते संगः भवता संगति अकर्मणि। इदानीम् अत्र अकर्मणि शब्दस्य अभिप्रायः कः? न कर्मणि अकर्मणि, अर्थात अनुचित कर्मणि। एतदपि अस्ति, न कर्मणि इति कर्मरहित न भवतु इत्यपि अस्ति। इदानीम् अनुचित कर्म तु कर्म एव अस्ति, कर्म त्रिविधम् अस्ति। अग्रे तस्य विषये वयं चिन्तयामः। परन्तु यदि अकर्मणि इत्युक्ते न कर्मणि, अनुचित कर्मणि, अर्थात यत् कर्म अहितकरम् अस्ति, यत् कर्म अस्माकं मार्गदर्शनं न करोति, अर्थात अस्माकमपि कल्याणं नास्ति, कस्यापि कल्याणं नास्ति, दुर्गति एव यदि तेन कर्मणा। यदा उदाहरणार्थम् इदानीं वर्तमानकालं पश्यन्तः स्मः, अस्माकं देशे एव शत्रवः तादृशाः सन्ति, येषां कारणात् देशद्रोहिणः सन्ति, तेषां कारणात् ये अकर्मणि लग्नाः, ते कर्म ते कुर्वन्ति कर्म एव, परन्तु तत् कर्म न तु आत्मकल्याणाय तेषां कृते, न समाजहिताय अस्ति, न राष्ट्रहिताय, न विश्वहिताय। अतः ते अकर्मणि लग्नाः। तो एवम् अभिप्रायः एषः, यत् तव भवतः अकर्मणि अपि संगः न भवतु, अर्थात यत् कर्म करणीयमस्ति तत् सर्वं विचिन्त्य एव करणीयम् इति अभिप्रायः। एतेन सह एव 48तमः श्लोकः अस्ति, योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय। इत्युक्ते वयं दर्शनानां विषये जानीमः यत् षड्दर्शनेषु तत्र पातञ्जलयोगसूत्रम् आयाति। तत्र योगस्य परिभाषा अष्टाङ्ग संगं त्यक्त्वा, संगः त्यक्त्वा आसक्तिं त्यक्त्वा। संगः कीदृशः? कदाचित् अस्माकं कर्म भवति तर्हि सिद्धिः भवति, कदाचित् असिद्धिः भवति। कदाचित् कर्म अस्माकं कार्यं सिद्धमपि भवति, न सिद्धि। सिद्धि असिद्धयोः स्थितिद्वयं भवति, कदाचित् सिद्धिः कदाचित् द्वयोरपि स्थितौ समो भूत्वा समानः भवति चेत् तत् समत्वभावः एव योगः इति उच्यते। अतः योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय, सिद्धि असिद्धयोः समो भूत्वा समत्वं योगः। अतः वयं योगस्थः भूत्वा यदि कर्माणि कुर्मः तदा एव अस्माकं जीवनं सार्थकम् इति। एतेन सह 49तमः श्लोकः अस्ति, दूरेण ह्यवरं कर्म बुद्धि योगात् धनञ्जय, बुद्धौ षण्मनविच्च कृपणः फलहेतवः इत्यपि अस्ति। कर्म बंधनम करोति, समतारहित बुद्धि, निकृष्ट बुद्धि द्वारा कृतं कर्म, बुद्धि रहित समतारहित बुद्धि द्वारा कृतं कर्म यदस्ति तत् निकृष्ट कर्म भवति। अतः समता बुद्धिः आश्रणीया, फलस्य हेतुः न भवतु इति। फलस्य हेतवः हेतु इति भूत्वा वयं कर्म न कुर्मः। अग्रे पंचः जहातिः उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व। योगः कर्मसु कौशलं, बहु महत्वपूर्णम्। युक्ता स्म न वा, योगयुक्तः भूत्वा कार्यं कुर्वन्तः स्म न वा। यदि कर्म योग कर्मसु योगः अस्ति, कर्मणि अस्माकं योगदृष्टिः अस्ति, सिद्धिः भवति वा असिद्धिः भवति वा, परन्तु उचितं कर्म एव, योगयुक्तं कर्म एव अस्माभिः करणीयम् इति दृष्टिः अस्ति चेत् तदा एव अस्माकं सार्थकता भवति। अतः अत्र कर्मसु योगः कौशलं। श्रूयते? श्रूयते श्रूयते महोदय। हरि ओम्। श्रूयते महोदय। तो अहं वदामि स्म, योगः कर्मसु कौशलम्। अत्र कर्मसु योगः कर्मसु कौशलम्
इति अभिप्रायः। एतस्य यदि अन्वयं कुर्मः तर्हि कर्म तु कर्म चौर्कर्म अपि अस्ति, परन्तु अत्र तथा नास्ति। कर्मसु योगः कौशलं यदि अभिप्रायः, यत् कर्मसु वयं यत् कमपि कर्म कर्मसु यत् किमपि कर्म कुर्मः तत्र योगदृष्टिः अस्माकं भवेत्, तदेव कौशलम् इति भवति। तृतीय अध्यायस्य 20तमः श्लोकः अस्ति। कर्मणैव हि संसिद्धिम् आस्थिता जनकादया लोकसंग्रहमैवापि सम्पश्यन् कर्तुम् अर्हसि। कर्मणैव हि संसिद्धिम् आस्थिता जनकादया। अत्र राजा जनकः योगी आसीत्, यद्यपि सः नृपः आसीत् तथापि सः यत् ब्रह्मज्ञानी इति वदन्ति जनाः, ततः पूर्वमपि बहवः तादृशः ये यो कर्मण संसिद्धिं प्राप्तवन्तः। अत्र एकम् आख्यानम् अहं वदामि। एकः महातपः नाम्ना मुनिः आसीत्। सः एकवारं तपस्यायां लग्नः आसीत्। एकस्य वटवृक्षस्य अधः उपविश्य सः तपस्यां करोति स्म। एकवारं सः तपस्या लग्न आसीत्, तर्हि तपस्या पुष्टः सः एकः बलाकाः वटवृक्षस्य उपरि बलाका बगुली इति, सा तस्य उपरि विष्ठां पुरुषं कृतवती। महातपा मुनि क्रुद्धः जातः। सः कोपदृष्ट्या तां दृष्टवान् तपस्या लग्नः। यदा सः कोपदृष्ट्या दृष्टवान् सा बलाका दग्धा अभवत्। दग्धा भूत्वा तस्य अग्रे पतिता। महातपा मुनि चिन्तितवान्, हो महान् मम तु महान् योग सिद्धिः जातः, अहं तु यत् यं कमपि कोपदृष्ट्या द्रष्टुं पश्यामि तस्य तु मृत्युः इति उक्ते अहं तु बहु महाज्ञानी अभवम्। अतः सः इदानीं तपस्या पूर्णा इति विचिन्त्य नगरं प्रति भिक्षाटनार्थं गृहद्वारोपरि भिक्षाटनस्य ध्वनि भिक्षां देहि इति कृतवान्। हरि ततः अन्तस्तात् ध्वनिः आगता यत् किञ्चित् तिष्ठतो, अहम् आगच्छामि, अहमि किञ्चित् स्थित्वा भवान् अनन्तरम् अहं भवते भिक्षा ददामि। तदा मुनिः चिन्तितवान्, अहं ज्ञानी अस्मि, एषा मम अवहेलनं करोति, कथमहम् एतत् सर्वं सम्यक् नास्ति इति कृत्वा बहु क्रुद्धः भवति। तदा सा गृहिणी, पतिव्रता गृहिणी अंतस्तादेव भवति। एषा घटना तु जंगले जाता, एषा अत्र गृहिणी अस्ति, एषा एतां घटनां कथं ज्ञातवती? अहं तु चकितः, पुनः चिन्तितवान्, इदानीं तु गृहे द्वारे स्थातव्यमेव भवेत्। द्वारे एव स्थितवान्। द्वारे स्थिता एव यदा सा गृहिणी बहिरागता, सा भिक्षाटनं दातुम् आगतवती। तदा सा मुनि महातपः पृष्टवान्, अरे अहं तु भिक्षाटनार्थम् आगतवान्, परन्तु एषा घटना या तत्र वने अभवत्, जङ्गले अभवत्, तां घटना भवती कथं ज्ञातवती? तदा सा वदति, ऋषे अहं सद्गृहस्थ अस्मि, मम गृहस्थजीवनस्य धर्मस्य मम मया सर्वदा सम्यक् पालनं क्रियते। मम यत् गृहस्था सन् यत् कर्मपि मया कर्तव्यं भवति तत् सर्वं कर्म अहं करोमि। मम पत्युः आज्ञानुसारं सर्वाणि कार्याणि सम्पादयामि। मम पतिः अपि गृहस्य सर्वाणि अपि कार्याणि परस्परं सहयोगं, वयं परस्परं सहयोगेन सर्वाणि कार्याणि सम्पादयामः। अतः अत्र मम पतिभक् सा गृहस्था पतिव्रता नारी ताम् उक्तवती ऋषिं, महातप ऋषिं, यदि भवान् इतोपि ज्ञातुम् इच्छति तर्हि नगरं गच्छतु, तत्र नगरे व्याधः अस्ति, धर्मव्याधः, तं गत्वा पृच्छतु।
श्रीमहातपः मुनिः तत्र गतवान्। गत्वा सः यदा दूरमेव स्थिता तत्र व्याधः मांसकर्तनं कुर्वन् आसीत्। दूरात् दृष्ट्वा तमुक्तवान् मुनये ऋषिराजाय नमो नमः इति। भवान् अत्र तया गृहस्थ महिलायाः प्रेषिता इति अहं मन्ये। मुनिः पुनः चकिता। स उक्तवान् एतत् सर्वम् एतत् धर्मव्याधः एतां घटनां कथं जानाति। पुनः सा धर्मव्याधं पृष्टवान्, अरे भवान् तु मांसविक्रयणस्य कार्यं करोति, एतत् सर्वं कार्यं कुर्वन् अपि भवता एतादृशं ज्ञानं कथमस्ति। तदा सः उक्तवान्, मांसविक्रयणं मम वंशपरम्परातः कार्यमस्ति। एतत् मम पूर्वजाः अपि एतत् कार्यं कुर्वन्ति, अहमपि एतदेव करोमि। परन्तु अहं कस्यापि जीवस्य हत्यां न करोमि, मांस विक्रयणमेव करोमि। हत्यां तु अन्यः कश्चित् करोति, किन्तु मम कार्यम् एतदेव। पुनः एतत् कार्यं सम्पाद्य अहं मातापित्रोः सेवां करोमि, गृहस्थजीवनस्य सर्वाणि कार्याणि करोमि, मातापित्रोः शायित्वा शयनं करोमि, मातापित्रोः भोजयित्वा भोजनं करोमि, मातापित्रोः सर्वाणि कार्याणि सम्पाद्य एव स्वस्य कार्याणि करोमि। मुनिः तु चकितः। अरे तदा स चिन्तित, तदा स ज्ञातवान् यतो अहो अत्र ज्ञान विघ्न अहंकारः कर्मणा जाति संसिद्धिम्। अतः कर्मणा सुकर्मणः सत्कर्मणः कर्तव्यकर्मणः मनुष्यः संसिद्धिं प्राप्नोति इति अभिप्रायः अस्ति। तो एवं वक्तुं शक्यते यत् कर्म कर्तव्यबुद्ध्या यदि क्रियते तेनैव अस्माकं कर्मयोगः सिद्ध्यते। तृतीयाध्यायस्य 21तमः श्लोकः अपि अस्ति। तत्रैव उक्तमस्ति, यज्जदाचरति श्रेष्ठस्तत्तदेवतरो जनाः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। यज्जदाचरति श्रेष्ठः। इदानीं वयं अस्माकं यदि परंपरां पश्यामः, अस्माकं ज्येष्ठाः श्रेष्ठाः तेषां परंपरायाः पालनं कुर्वन्तः वयं कार्याणि कुर्मः। बह्व्यः परंपराः अस्माकं देशे तादृशाः सन्ति। परंपरा अस्माकं श्रेष्ठैः अस्माकं ज्येष्ठैः निर्मिताः। तासां परंपराणां कारणं किमस्ति तदपि वयं कदाचित् न जानीमः। लोकपरम्पराः तादृश्याः अपि सन्ति, यासां परम्पराणां विषये अस्माकं ज्ञानं न भवति। परन्तु तथापि अस्माकं पूर्वजैः सा परम्पराः वैज्ञानिकदृष्ट्या स्थापिताः, तेषां पालनम् अस्माभिः करणीयं भवति इति तदर्थम् उक्तमस्ति, यज्जदाचरति श्रेष्ठः तत्तदेवेतरो जनाः। चतुर्थ अध्यायस्य षोडशः श्लोकः अस्ति। अत्र बहु गम्भीरः प्रश्नः अस्ति, किं कर्म किम् अकर्मेति कवयोऽपि अत्र मोहिताः। इदानीं कर्म किं कर्म अकर्मेति कवयो मोहिताः, तत्ते कर्म वक्ष्यामि यद्ध्यात्वा मुक्ष्यसे। इदानीं कर्म किम् अकर्म इति कवयः, विद्वांसः, पण्डिताः, बुधाः सर्वे अत्र मोहिताः सन्ति। अरे किम् अष्टादशः श्लोकः 17 श्लोक 18 द्वितीयाध्याय चतुर्थाध्यायस्य 18 श्लोकः अस्ति। तं श्लोकं प्रदर्शयति चेत् मम 18 एकनिमेषः जी अत्र चतुर्थाध्यायस्य अत्र अस्ति कर्मण्यकर्म यः पश्येत् कर्मण्यकर्म यः पश्येत्
अकर्मणि यः कर्म स बुद्धिमान् मनुष्यस्य स युक्तः कृत्सन् कर्म कृत्सन् कर्म कर्मणि अकर्म अर्थात कर्मणि यः अकर्म पश्येत् अर्थात बुद्धियुक्तः भूत्वा यत् किमपि कर्म करोति यः कर्मणि यः मनुष्य सः कृत्सन् कर्म यः बुद्धिमान् स बुद्धि मनुष्येषु स बुद्धिमान् अस्ति यः कर्मणि अकर्म पश्येत् यः अकर्मणि कर्म च पश्येत् स मनुष्येषु स मनुष्य मानवेषु स युक्तः स सर्वं तस्य सर्वं वेदज्ञानं भवति श्रेष्ठ कर्म विषये सः जानाति इति अभिप्रायः। इदानीम् इतः अग्रिम सप्तदश श्लोक उपरि अस्ति तत्र उक्तमस्ति कर्मणः अपि बोधव्यं विकर्मणा अकर्मणा बोधव्यं गहना कर्मणो गति कर्मणा गति तु बहु विचित्रा अस्ति। इदानीम् अत्र कर्म अकर्म विकर्म इति विषये उक्तमस्ति। इदानीं कर्म किमस्ति अकर्म किमस्ति विकर्म किमस्ति एतस्मिन् विषये अपि सन्देहः। इदानीं कर्म कर्म भवति सकाम शास्त्र उक्त विधि द्वारा कृतं कर्म सकर्म इति गीतानुसारम् एतद् उक्तमस्ति। कर्म सकाम यस्य कर्मणः कामना सकाम सकाम परन्तु शास्त्र विहितं भवेत् शास्त्र द्वारा अंगीकृतं भवेत् सा क्रिया शास्त्र विहिता भवेत् सा क्रिया एव कर्म इति उक्तमस्ति। पुनः अकर्म अकर्म किमस्ति न कर्म अकर्म इत्यपि अस्ति परन्तु अत्र अकर्म इत्यस्ति यत्र स्वस्य कृते किमपि न क्रियते यत् कर्मपि क्रियते तस्य कर्मस्य समता बुद्धि द्वारा कृतं कर्म परोपकारार्थं कृतं कर्म अन्येषां कल्याणाय कृतं कर्म अत्र गीतानुसारं कृष्णेन उपदेशानुसारम् अत्र यत् कर्म परोपकारार्थं परकल्याणार्थं यत्र स्वस्य कृते किमपि अवधानं नास्ति तत् कर्म अकर्म इति विहितमस्ति। पुनः विकर्म किमस्ति कर्म अस्ति यत् कर्म परपीडनाय भवति। इदानीं समसामयिकं पश्यामः चेत् विकर्म एव अस्ति यत्र स्वस्यापि नाशः अन्यस्यापि नाशः सर्वस्यापि नाशः एव भवति इति विकर्म। कर्म किं कर्म किम कर्म अत्र कवयोपि उपरि आगतमेव। अतः कर्म अकर्म विकर्म एतत् त्रिविधं कर्म अस्ति अस्माकं जीवने। एतत् अस्माकं हस्ते अस्ति यत् वयं कीदृशं कर्म कुर्मः। अतः सर्वे समारम्भः काम संकल्प विवर्जिता अग्रिम एव श्लोकः अस्ति 19 श्लोकः अस्ति तस्य सर्वे समारम्भा काम संकल्प विवर्जिता ज्ञानाग्नि दग्ध कर्माणं तम आहु पंडितं बुधाः 19 श्लोकः अस्ति। कर्म तु सर्वे कुर्वन्ति एव परन्तु यस्य सर्वे समारम्भा काम संकल्प विवर्जिताः यः सर्वाणि कर्माणि काम संकल्पं कामनारहितं भूत्वा काम संकल्प विवर्जिताः करोति यस्य सर्वे समारम्भा काम संकल्प विवर्जिताः यस्य सर्वाणि कर्माणि कामनारहितानि भवन्ति अर्थात ज्ञानाग्नि दग्ध कर्माणं ज्ञानाग्नि द्वारा सर्वाणि कर्माणि अन्यार्थ अग्नि द्वारा भस्मीकृतवान् भवति तं जनं पंडितं वदन्ति इति बुद्धिमन्तः। सब जनः सब मनुष्य एव बुद्धिमान् भवति।
एवं यदि वयं सम्पूर्ण गीतां पश्यामः तर्हि त्यक्त्वा कर्मफलसङ्गां नित्यतृप्तो निराश्रया कर्मणि अभिप्रेतोऽपि नैव किञ्चित् करोति सः। अन्तं यदि गीतां पश्यामः तर्हि शताधिकश्लोकाः एतस्मिन् विषये अस्मान् बोधयन्ति यत् किं कर्म किम् अकर्म कवयोः यद्यपि अत्र मोहिताः सन्ति तथापि गीतायाम् एतादृशानि बहूनि सूत्राणि सन्ति। तत्र तेषां सूत्राणाम् अनुसरणं कृत्वा वयं सर्वमपि स्वस्य जीवनस्य सर्वाणि अपि कार्याणि यदि योगयुक्ताः भूत्वा कुर्मः तर्हि अस्माकं जीवनं वयं व्हाट्सएप पे सार्थकं मैंने कर्तुं जैसे वो शक्नुमः। मीटिंग नंबर और गीतायाः पासवर्ड शेयर अध्ययनं कीजिए आपके पास। एतानि गीतायाः हाँ जी गुरुजी। श्लोकाः सर्वेपि श्लोकाः जीवनसूत्राणि सन्ति, परन्तु एतेषां सार्थकता अस्माभिः स्वस्य बुद्ध्यनुसारं स्वस्य यतोहि मानवस्य कर्म निश्चित रूप से मानवः कर्म करोति, परन्तु कर्म गति अपि तत्र कर्मफलमपि त्रिविधं भवति। मनुष्यस्य जीवने मैं भूल गया। क्रियमाण कर्म, प्रारब्ध कर्म, संचित कर्म इत्यपि भवति। क्रियमाण कर्म तु मनुष्यस्य हस्ते अस्ति, परन्तु संचित तथा प्रारब्ध कर्म तु पूर्वजन्मनः एवम् उक्तमस्ति। कुत्रपि शास्त्रे उक्तमस्ति गवाम सहस्रेषु यथा वत्सो विन्दति मातरं पूर्वजन्मकृत कर्म कर्तारमनुधावति। अर्थात यदि अस्माकं परम्परायाम् अस्ति यत् बाल्ये यदि गोः दुग्धं पीतं भवति तर्हि बुद्धिमान् भवति शिशुः, शनैः शनैः सः बुद्धिमान् भवति। तदर्थमेव वयं वदामः यत् देशी गोः वंशः यदि भवति अस्माकं देशे तर्हि तेन वयं बुद्धिमन्तः भवामः इति। किन्तु तस्य एकम् अन्यदपि अस्ति, यदि सहस्रगावाः अपि कुत्रापि बद्धाः भवन्ति तर्हि वत्सः यः अस्ति गोवत्सः सः स्वस्य मात्रम् अन्विष्य तत्रैव प्राप्नोति यत्र तस्य माता बद्धा भवति। सः अन्यस्य गोः समीपं कदापि न गच्छति। अन्याः गावः भवन्ति तत्र गोशालायां कस्यापि समीपं सः न गच्छति। सः स्वमात्रम् अन्वेषयति, तत्रैव गच्छति, तस्या एव दुग्धं गत्वा सः पिबति। परन्तु अन्येषु यथा महिष्या इत्यादि भवन्ति तत्र तस्य किं शिशुः तु तस्य स तु कस्यापि महिष्याः अधः गत्वा दुग्धं पातुं, परन्तु गोः वत्सस्य एतदेव वैशिष्ट्यं भवति। सः स्वमातुः अन्वेषणं करोति, तथैव पूर्वजन्मकृतकर्म कर्तारमनुधावति। तथैव मनुष्यस्य जन्मजन्मनः कृतानि यानि कर्माणि भवन्ति तस्य अनुधावनं कुर्वन्ति एव। अतः तदर्थमेव वयं वदामः मनुष्यः मानवजीवनं भोगयोनि तु नास्ति, योगयोनि अस्ति, परन्तु अत्र योगयोनि तदर्थमपि अस्ति यत् अत्र मनुष्यस्य त्रिविधं यत् कर्म अस्ति तत् तेन सह जन्मजन्मान्तरपर्यन्तं गच्छति कर्तुं शक्नुवन्ति। देवताः अपि पुनः देवानां कर्म अपि देवत्वं प्राप्य समाप्तं भवति। ते पुनः तादृशं कर्म कर्तुं समर्थाः न भवन्ति यादृशं कर्म मनुष्याः कृत्वा देवत्वं प्राप्तुं शक्नोति। अतः वयं यत्किमपि कर्म कुर्मः तत्र गीता अनुसारं यदि स्वस्य जीवने अहं तु सामान्यः कश्चन गीतायाः अध्ययनकर्ता अस्मि, किञ्चित् मध्ये मध्ये पठामि, तेन एतत् किञ्चित् ज्ञानं मया किञ्चित् अधीतं यद् भवतां समक्षे मया प्रस्तुतीकृतम्। अत्र सारो हंसो हि क्षीरमादत्ते तन्मिश्रा वर्जत्यापा एका सूक्तिः अस्ति। यत् अस्माकं हिताय अस्ति तत् सर्वम् अङ्गीकरणीयं, यत् हिताय नास्ति तत् सर्वं त्यक्तव्यमेव। मया यत् किमपि उक्तं स्वबुद्ध्या उक्तम्, अत्र यत् उचितमस्ति तद् भवति, तद् न स्वीकरणीयम् इति। परन्तु गीतायां तादृशं किमपि तथा न अस्ति एव यत् न स्वीकर्तुं शक्यते। सर्वमपि जीवनं सार्थकं कर्तुं गीतायाम् उक्तं सर्वमपि अस्माकं हिताय एव अस्ति। सर्वम् अस्माकं
हितकारी एव अस्ति। तदर्थमेव गीतायाम् 18 अध्यायेषु भगवता श्रीकृष्णेन एतत् सर्वम् उक्तमस्ति। तत्र योगः कर्मसु कौशलं बहु गभीरः विषयः अस्ति। एतस्मिन् विषये बहु अधिकम् अध्ययनं कृत्वा दिनानुदिनं पंडिताः एकैकं श्लोकम् अधिकृत्य बहु किमपि वक्तुं शक्नुवन्ति इति शक्यमस्ति। सर्वेषां तादृशी बुद्धिः कदाचित् भवति वा न भवति, परन्तु विद्वांसः अत्र गीतायाः उपरि एतदेव उक्त्वा सर्वेषां कृते शुभकामनां दत्त्वा पुनः वयं सर्वेपि स्वस्व अनुगुणं स्वस्य गृहे कार्याणि कुर्मः। पुनः भगवन्तं प्रार्थयामः यत् यथा शीघ्रं कोरोना विषाणु अस्माकं विश्वं शान्तं करोतु। कोरोना विश्वतः बहिर्गच्छेत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखं वा भवेत् इति उक्त्वा सर्वान् प्रणम्य करोमि। सर्वेषां बहुशः धन्यवादाः, नमो नमः, अभिनन्दनानि। ओम जी महोदय, धन्यवादः। अत्यन्तं वयम् उपकृताः आत्मानं। हरिदेव महोदयाः अत्र सन्ति एव, तर्हि एतेषां हार्दिकं वयं धन्यवादं वचांसि व्याहरामः। अद्य अस्माकम् अस्या संस्कृतव्याख्यानमालायाः प्रथमं पुष्पम् अस्माभिः मालायां स्थापितं। तर्हि यथा अस्माकं पुष्पैः सह माला निर्मिता भवति, तथा अस्यां पुष्पमालायामपि संस्कृतमालिकायां वयम् एकमेकं पुष्पं संयोज्य सम्पूर्णां मालां कर्तुं वयम् इच्छामः। महोदय एव प्रारम्भं करोति चेत् हरिदेवजी। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः सर्वेषाम्।